ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಮಾಘ ಚತುರ್ಥಿಯಂದು ನಾವು ವನದುರ್ಗಾ ಮಾತೆಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಶಕ್ತಿಶಾಲಿ ವನದುರ್ಗಾ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಅಸಾಧ್ಯವಾದ ಕಾರ್ಯ ಕೂಡ ಸಾಧ್ಯವಾಗ್ತದೆ. ಯಾವುದಾದರೂ ಚಿಂತೆ ತುಂಬಾ ಸಮಯದಿಂದ ಕಾಡ್ತಿದ್ರೆ ಆ ಚಿಂತೆಗಳು ಪರಿಹಾರವಾಗ್ತವೆ. ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿ ಸಿಗ್ತದೆ. ರಾತ್ರಿ ಉತ್ತಮ ಗುಣಮಟ್ಟದ ನಿದ್ದೆ ಬರ್ತದೆ. ಕೆಟ್ಟ ಕನಸುಗಳು ಬೀಳುವುದಿಲ್ಲ. ಎಲ್ಲಾ ರೀತಿಯ ಶತ್ರುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ. ಎಲ್ಲಾ ರೀತಿಯ ಶತ್ರುಗಳಲ್ಲಿ ಹಿತಶತ್ರುಗಳು ಮತ್ತು ಗುಪ್ತ ಶತ್ರುಗಳು ಕೂಡ ಬರ್ತಾರೆ. ಎಲ್ಲಾ ರೀತಿಯ ಭಯ ನಾಶವಾಗ್ತದೆ. ಎಲ್ಲಾ ರೀತಿಯ ಭಯ ಅಂದ್ರೆ ಮೃತ್ಯು ಭಯ ಮತ್ತು ಭವಿಷ್ಯದ ಭಯ. ಈ ಎರಡು ಭಯವೂ ಸಹ ಈ ಮಂತ್ರದಿಂದ ನಾಶವಾಗ್ತದೆ. ಸರ್ಪ ಭಯ ಕೂಡ ನಾಶವಾಗ್ತದೆ. ಜೊತೆಗೆ ಧನ ಸಂಪತ್ತು ಮತ್ತು ಸಮೃದ್ಧಿಯೂ ಕೂಡ ತ್ವರಿತವಾಗಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಹಾಗೂ ಆರೋಗ್ಯ ರಕ್ಷಣೆ ಆಗ್ತದೆ. ತುಂಬಾ ಹೆಚ್ಚು ಸಮಸ್ಯೆ ಇರುವವರು ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ 6 ತಿಂಗಳುಗಳ ಕಾಲ 108 ಬಾರಿ ಕೇಳಿ. 6 ತಿಂಗಳ ನಂತರ ನಿಮಗೆ ಅನುಕೂಲ ಆದ ಹಾಗೆ 32 ಬಾರಿ ಅಥವಾ 108 ಬಾರಿ ಮಂತ್ರವನ್ನು ಕೇಳಿ. ಈ ಶಕ್ತಿಶಾಲಿ ವನದುರ್ಗಾ ಮಂತ್ರದ ಅರ್ಥ ಹೀಗಿದೆ. ಇಲ್ಲಿ ಓಂ ಅನ್ನುವುದು ಪ್ರಣವ ಮಂತ್ರ. ಉತ್ತಿಷ್ಠ ಪುರುಷಿ ಅಂದ್ರೆ ತಮ್ಮಲ್ಲಿ ಪ್ರಾರ್ಥಿಸುವವರನ್ನು ಎತ್ತರಕ್ಕೆ ಎಬ್ಬಿಸುವ ದೇವಿ ಅಂತ. ಕಿಂ ಸ್ವಪಿಷಿ ಭಯಂ ಮೇ ಸಮುಪಸ್ಥಿತಂ ಅಂದ್ರೆ ಯಾರನ್ನು ತಾಯಿ ಎತ್ತರಕ್ಕೆ ಎಬ್ಬಿಸುತ್ತಾರೋ ಅವರ ಬಳಿ ಕೆಟ್ಟ ಕನಸುಗಳು ಮತ್ತು ಭಯ ಬರುವುದಿಲ್ಲ. ಯದಿ ಶಕ್ಯಂ ಅಶಕ್ಯಂ ಅಂದ್ರೆ ಅಸಾಧ್ಯವನ್ನು ಕೂಡ ಸಾಧ್ಯ ಮಾಡುವ ತಾಯಿ ಅಂತ. ತನ್ಮೇ ಭಗವತಿ ಶಮಯ ಅಂದ್ರೆ ನಮ್ಮ ಪ್ರಾರ್ಥನೆ ಭಗವತಿ ವನದುರ್ಗೆ ತಾಯಿಯನ್ನು ತಲುಪಲಿ ಅಂತ. ಸ್ವಾಹ ಅನ್ನುವುದು ಈ ಮಂತ್ರದ ಶಕ್ತಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶಿವದೇವರ ಶಂಭು ಹೆಸರಿನ ಅರ್ಥವೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಮೇಲಿನ ಎಲ್ಲವೂ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎನ್ ಗಾಯತ್ರಿ. ಎನ್ ಗಾಯತ್ರಿಯವರೇ, ಸದಾ ಭಕ್ತಿ ಮಾಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವನದುರ್ಗಾ ತಾಯಿಗೆ ಎಷ್ಟು ಕೈಗಳಿವೆ? ಎ 5, ಬಿ 6, ಸಿ 7, ಡಿ 8. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವನದುರ್ಗಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ವನದುರ್ಗಾ ಮಾತೆ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲ್ಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषि किं स्वपिषि भयं मे समुपस्थितं। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ। उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ॐ उत्तिष्ठ पुरुषी किं स्वपिषि भयं मे समुपस्थितम्। यदि शक्यमशक्यं हुं तन्मे भगवति शमय स्वाहा। ಧನ್ಯವಾದಗಳು.